मुखादिति यज्ञमुखात् ऋद्ध्या अग्नेः अग्नेर्देवतायै देवतायै नैति येत्यष्टौ अष्टौ सावित्राणि भवन्ति भवन्त्याहुतिः आहुतिर्नवमी आहुतिरित्याहुतिः नवमी त्रिवृतमेव त्रिवृतमिति त्रिवृतम् एव यज्ञमुखे यज्ञमुख इति यज्ञमुखे वियातयति यदि कामयेत छन्दागुंसि यज्ञयशसेनार्पयेयम् यज्ञयशसेनेति यज्ञयशसेन अर्पयेयमिति ऋचमन्तमाम् कुर्यात् छन्दागुंसि छन्दागस्येव यज्ञयशसेनार्पयति यज्ञयशसेनेति यज्ञयशसेन अर्पयति यदि कामयेत यजमानम् यज्ञयशसेनार्पयेयम् यज्ञयशसेनेति यज्ञयशसेन अर्पयेयमिति यजुरन्तमम् कुर्यात् यजमानमेव यज्ञयशसेनार्पयति यज्ञयशसेनेति यज्ञयशसेन अर्पयत्यृचास्तोमम् स्तोमगुंसम् अर्धयेति आह समृद्ध्यै चतुर्भिः समृद्ध्यानिति समृद्ध्यै चतुर्भिरिति चतुर्भिः अभ्रिमा आदत्ते चत्वारि छन्दागुंसि छन्दोभिरेव छन्दोभिरिति छन्दःभिः एव देवस्य त्वा सवितुः प्रसव इति प्रसवे आह प्रसूत्या अग्निः प्रसूत्यादिति प्रसूत्ये देवेभ्यो निलायत स वेणुम् प्राविशत् अविशत्सः स एतामूतिमनो अनुसम् समचरत् यद्वेणोः सुशिराभ्रिः भवति सयोनित्वाय सयोनित्वायेति सयोनित्वाय स यत्रावसत् यत्र अवसत्तत् तत्कृष्णमभवत् कल्माषी भवति रूपसमृद्ध्या उभयतः
रूपसमृद्ध्या इति रूपसमृद्ध्यै उभयतः क्षोर्भवति उभयतः क्षो इत्युभयतः क्षोः भवतीतः इतश्च चामुतः अमुतश्च चार्कस्य अर्कस्यावरुद्ध्यै अवरुद्ध्यै व्याममात्री अवरुद्ध्या इत्यवरुद्ध्यै व्याममात्रे भवति व्याममात्रेति व्याममात्रे भवत्येतावत् एतावद्वै वै पुरुषे वीर्यम् वीर्यम् वीर्यसंहिता परिमिता वीर्यसंहितेति वीर्यसंहिता अपरिमिता भवति अपरिमितेत्यपरिमिता भवत्यपरिमितस्य अपरिमितस्यावरुद्ध्यै अपरिमितस्येत्यपरिमितस्य अवरुद्ध्यैः अवरुद्ध्या इत्यवरुद्ध्यै यो वनस्पतीनां फलग्रहिः सः फलग्रहिरिति फलग्रहिः स येषाम् वीर्यवान् फलग्रहिः वीर्यवानिति वीर्यवान् फलग्रहिर्वेणुः फलग्रहिरिति फलग्रहिः वेणुर्वैणवी वैणवी भवति वीर्यस्यावरुद्ध्यै अवरुद्ध्या इत्यवरुद्ध्यै व्यर्थम् वै व्यर्थमिति वीर्थम् वा एतद्यज्ञस्य यदयजुष्केण अयजुष्केण क्रियते अयजुष्केणेत्ययजुःकेन क्रियत इमामगर्भणन् रशनामृतस्येति अश्वाभिधानीमित्यश्वाभिधानीम् आदत्ते दत्ते यजुष्कृत्यै यज्ञस्य यजुष्कृत्यै यज्ञस्य समृद्ध्यै प्रतोर्तम् समृद्ध्या इति समृद्ध्यै प्रतोर्तम् वाजिन् प्रतोर्तमिति प्रतोर्तम् वाजिन्ना द्रवेति इत्यश्वम् अभिदधाति रूपमेव अस्यैतत् एतन्महिमानम् व्याचष्टे युञ्जाथा इति आचष्टे युञ्जाथा रासभम् युवमिति गर्दभमसति असत्येव गर्दभम् प्रति प्रतिष्ठापयति स्थापयति तस्मात् अश्वात् गर्दभो सत्तरः असत्तरो योगे असत्तर इत्यसत्तरः योगे तवस्तरम् योगे इति योगे तवस्तरमिति तवः तरम् आह योगे एव योग इति योगे एवैनम् येनैयुङ्क्ते
युङ्क्ते वाजे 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 हवामहे वाजे वाजे इति वाजे वाजे हवामः इति इत्याह आहान्नम् अन्नं वै वाजः वाजोऽन्नम् अन्नमेव एवाव अवरुन्धे रुन्धे सखायः सखाय इन्द्रम् इन्द्रमूतये ऊतय इति इत्याह आहेन्द्रियम् इन्द्रियमेव एवाव अवरुन्धे रुन्धे गृह अग्निर्देवेभ्यः देवेभ्यो निलायत निलायत तम् प्रजापतिः प्रजापतिरनो प्रजापतिरिति प्रजापतिः अन्वविन्दत् अविन्दत् प्राजापत्यः प्राजापत्योऽश्वः प्राजापत्य इति प्राजापत्यः अश्वोऽश्वेन अश्वेन संहरति भरत्यनुविद्यै अनुविद्यै पापवस्य अनुविद्या इत्यनो विद्यै पापवस्य संवै पापवस्य समिति पापवस्य वा एतत् क्रियते क्रियते यच्छ्रेयसा श्रेयसा च पापीयसा पापीयसा च समानम् कर्म कर्म कुर्वन्ति पापीयान् हि अश्वाद्गर्दभः गर्दभोऽश्वम् अश्वम् पूर्वम् नयन्ति पापवस्य सस्य व्यावृत्यै पापवस्य सस्येति पापवस्य सस्य व्यावृत्यै तस्मात् व्यावृत्या इति व्यावृत्यै तस्मात् श्रेयागुंसम् पापीयान् पश्चादनो अन्वेति येति बहुर्वै भवतो भ्रातृव्यो भवतीव इव खलु वै वा एषयः योऽग्निम् चिनुते वज्र्यश्वः अश्वः प्रतोर्वन्निति प्रतोर्वन् ये हि अवक्रामन्नदस्ति अवक्रामन्नित्यवक्रामन् अधस्तेरिति इत्याह आह वज्रेणैव एव पापानम् भ्रातृव्यमव अवक्रामति रुद्रस्य गाणपत्यादिति गाणपत्याद् इत्याह आह रौद्रा वै पशवो रुद्रादेव एव पशून् निर्याच्यात्मने निर्याच्येति नियाच्य आत्मने कर्म कुरुते पूष्णा सयुजा सयुजेति सयुजा सहेति इत्याह आह पूषा वै अध्वनागुं सन्नेता समष्ट्यै सन्नेतेति
इति संमेता समष्ट्यै पुरीषायतनः समष्ट्या इति समष्ट्यै पुरीषायतनो वै पुरीषायतन इति पुरीष आयतनः वा एषः एष यदग्निः अग्निरङ्गिरसः अङ्गिरसो वै वा एतमग्रे अग्रे देवतानां समभरन् अभरन् पृथिव्याः सधस्थादग्निम् सधस्थादिति सधस्थात् अग्निम् पुरेष्यमङ्गिरस्वत् अङ्गिरस्वदच्छ अच्छेहि इहीति इत्याह आह सायतनमेव सायतनमिति सायतनम् एनं देवताभिः संभरति भरत्यग्निम् पुरेष्यमङ्गिरस्वत् अङ्गिरस्वदच्छ अच्छेमः इम इति इत्याह आहयेन येन सङ्गच्छते वाजम् सङ्गच्छते इति सङ्गच्छते वाजमेव अस्य वृन्ते प्रजापतये प्रतिप्रोच्य प्रजापतय इति प्रजापतये प्रतिप्रोच्याग्निः प्रतिप्रोच्येति प्रतिप्रोच्य अग्निः संभृत्य इति संभृत्यः आहुर्यम् इयं वै प्रजापतिः प्रजापतिस्तस्याः प्रजापतिरिति प्रजापतिः तस्या एतत् श्रोत्रम् यद्वल्मीकः अग्निम् पुरेष्यमङ्गिरस्वद्भरिष्यामः भरिष्याम इति वल्मीकवपामिति वल्मीकवपाम् उपतिष्ठते साक्षादेव साक्षादिति साक्षात् एव प्रजापतये प्रतिप्रोच्य प्रजापतय इति प्रजापतये प्रतिप्रोच्याग्निम् प्रतिप्रोच्येति प्रतिप्रोच्य अग्निम् संभरति भरत्यग्निम् अग्निम् पुरेष्यमङ्गिरस्वत् अङ्गिरस्वद्भरामः भराम इति इत्याह आहयेन येन सङ्गच्छते वाजम् सङ्गच्छत इति सङ्गच्छते वाजमेव अस्य वृन्ते नो अन्वग्निः अग्रमख्यते अख्यदिति इत्याह आहानख्यात्यै अनख्यात्या आगत्य अनख्यात्या इत्यनोख्यात्यै आगत्य भाजी आगत्येत्यागत्य वाज्यध्वनः अध्वन आक्रम्य वाजिन्य आक्रम्येत्याक्रम्य वाजिन् पृथिवीमिति इत्याह आहेच्छति इच्छत्येव एनम् पूर्वया विन्दत्युत्तरया द्वाभ्याम् उत्तरयेत्युत्तरया
द्वाभ्यामा आक्रमयति क्रमयति प्रतिष्ठित्यै प्रतिष्ठित्या अनलोपाभ्याम् प्रतिष्ठित्या इति प्रतिष्ठित्यै अनलोपाभ्याम् तस्मात् अनलोपाभ्यामित्यनो रूपाभ्याम् तस्मादनुरूपाः अनलोपाः पशवः अनलोपा इत्यनो रूपाः पशवः प्रजायन्ते जायन्ते द्योः योस्ते ते पृष्ठम् पृष्ठम् पृथिवी पृथिवी सधस्थम् सधस्थमिति सधस्थमिति सधस्थम् इत्याह आहैभ्यः येभ्यो वै वा एतम् लोकेभ्यः लोकेभ्यः प्रजापतिः प्रजापतिः सन् प्रजापतिरिति प्रजापतिः समैरयत् ऐरयद्रूपम् रूपमेव एवास्य अस्यैतत् एतन्महिमानम् महिमानम् व्याचष्टे व्याचष्टे वज्री व्याचष्ट इति वि आचष्टे वज्री वै वा एषः एष यत् यदश्वः अश्वो दद्भिः दद्भिरन्यतो दद्भ्यः दद्भिरिति दद्भिः अन्यतो दद्भ्यो भूयान् अन्यतो दद्भ्य इत्यन्यतो दद्भ्यः भूयान् लोमभिः लोमभिरुभयादद्भ्यः लोमभिरिति लोमभिः उभयादद्भ्योऽयम् उभयादद्भ्य इत्युभयादद्भ्यः यन् दृश्यात् दृश्यात्तम् तमधस्पदम् अधस्पदम् ध्यायेत् अधस्पदमित्यधः पदम् ध्यायेत् वज्रेण वज्रेणैव एवैनम् येनम् शृणुते शृणुत इति शृणुते उत्क्राम क्रामोत् उदक्रमीत् अक्रमीदिति इति द्वाभ्यामुत् उत्क्रमयति क्रमयति प्रतिष्ठित्यै प्रतिष्ठित्या अनुरूपाभ्याम् प्रतिष्ठित्या इति प्रतिष्ठित्यै अनुरूपाभ्याम् तस्मात् अनुरूपाभ्यामित्यनुरूपाभ्याम् तस्मादनुरूपाः अनुरूपाः पशवः अनुरूपा इत्यनुरूपाः पशवः प्रजायन्ते जायन्ते पः अप उपसृजति सृजति यत्र यत्र वै वा आपः आप उपगच्छन्ति उपगच्छन्ति तत् उपगच्छन्तीत्युपगच्छन्ति तदोषधयः ओषधयः प्रतितिष्ठन्ति तिष्ठन्त्योषधीः ओषधीः प्रतितिष्ठन्ति प्रतितिष्ठन्ते पशवः प्रतितिष्ठन्तेरिति प्रतितिष्ठन्ति पशवो नो प्रतितिष्ठन्ति तिष्ठन्ति पशून् पशून् यज्ञः यज्ञो यज्ञम् यज्ञम् यजमानः यजमानो यजमानम् यजमानम् प्रजाः प्रजास्तस्मात् प्रजा इति प्रजाः तस्मादपः अप उपसृजति सृजति प्रतिष्ठित्यै प्रतिष्ठित्यै यत् प्रतिष्ठित्या इति प्रतिष्ठित्यै यदध्वर्युः अध्वर्युरनग्नौ अनग्नावाहुतिम् आहुतिम् जुहुयात् आहुतिमित्याहुतिम्
जुहुयादन्धः अन्धोऽध्वर्युः अध्वर्युः स्यात् स्याद्रक्षागंसि रक्षागंसि यज्ञगं हन्युः हिरण्यमुपास्य उपास्य जुहोति उपास्येत्युपास्य जुहोत्यग्निवति अग्निवत्येव अग्निवतीत्यग्निवति एव जुहोति जुहोतिना नान्धः अन्धोऽध्वर्युः अध्वर्युर्भवति भवति न यज्ञगं रक्षागंसि घ्नन्ति जिघर्म्यग्निम् मनसा घृतेनेति इत्याह अभिगच्छति प्रतिक्ष्यन्तम् अभिगच्छतीत्यभिगच्छति प्रतिक्ष्यन्तम् भुवनानि प्रतीक्ष्यन्तमिति प्रतीक्ष्यन्तम् भुवनानि विश्वेति इत्याह आह सर्वगं हि एष प्रत्यङ्क्षेति पृथन्तिरश्चा वयसा बृहन्तमिति इत्याह आहल्पः अल्पो हि एष जातो महान् भवति व्यजिष्ठमन्नम् अन्नगं रभसं विदानमिति इत्याह आहान्नम् अन्नमेव एवास्मै स्वदयति सर्वमस्मै स्वदते यः एवं वेदा जिघर्मि वचसा घृतेनेति आह तस्मात् यत्पुरुषो मनसाभिगच्छति तत् अभिगच्छतीत्यभिगच्छति तद्वाचा वदति अरक्षसेति इत्याह रक्षसामपहत्यै मर्यश्रीः अपहत्या इत्यपहत्यै मर्यश्री स्पृहयद्वर्णः मर्यश्रीरिति मर्यश्रीः स्पृहयद्वर्णो अग्निः स्पृहयद्वर्ण इति स्पृहयते वर्णः अग्निरिति इत्याह आह अपचितिमेव अपचितिमित्यपचितिम् अस्मिन् दधात्यपचितिमान् भवति अपचितिमानित्यपचितिमान् भवति यः एवं वेद मनसा तु वै तामाप्तुमर्हति यामध्वर्युः अध्वर्युरनग्नौ आहुतिम् जुहोति आहुतिमित्याहुतिम् जुहोति मनस्पतिभ्याम् जुहोत्याहुत्योः आहुत्योरात्यै आहुत्योरित्याहुत्योः आद्यैद्वाभ्याम्
द्वाभ्यां प्रतिष्ठित्यै प्रतिष्ठित्यै यज्ञमुखे यज्ञमुखे प्रतिष्ठित्या इति प्रतिष्ठित्यै यज्ञमुखे यज्ञमुखे वै यज्ञमुखे यज्ञमुख इति यज्ञमुखे यज्ञमुखे वै क्रियमाणे क्रियमाणे यज्ञगुं रक्षागुंसि रक्षागुंसि जिघागुंसन्ति जिघागुं सन्त्येतरिहि एतरिहि खलु खलु वै वा एतद्यज्ञमुखम् यज्ञमुखं यरिहि यज्ञमुखमिति यज्ञमुखम् यर्ह्येन दाहुतिः आहुतिरश्नुते आहुतिरित्याहुतिः अश्नुते परिलिखति लिखति रक्षसाम् रक्षसामपहत्यै अपहत्यै तिसृभिः अपहत्या इत्यपहत्यै तिसृभिः तिसृभिरिति तिसृभिः परिलिखति लिखति त्रिवृत् त्रिवृद्वै त्रिवृदिति त्रिवृत् वा अग्निः अग्निर्यावान् यावानेव एवाग्निः अग्निस्तस्मात् तस्माद् रक्षागुंसि रक्षागस्य अपहन्ति हन्ति गायत्र्या गायत्र्या परिलिखति लिखति तेजः तेजो वै गायत्री गायत्री तेजसा तेजसैव एवैनम् परिगृह्णाति गृह्णाति त्रिष्टुभा परिलिखति लिखति इन्द्रियम् वै त्रिष्टुके त्रिष्टुगिन्द्रियेण इन्द्रियेणैव एवैनम् परिगृह्णाति गृह्णात्यनुष्टुभा अनुष्टुभा अनुष्टुभेत्यनोस्तुभा परिलिखति लिखत्यनुष्टुप् अनुष्टुप् सर्वाणि अनुष्टुभित्यनोस्तुप् सर्वाणि छन्दागुंसि छन्दागुंसि परिभोः पर्याप्त्यै परिभोरिति परिभोः पर्याप्त्यै मध्यतः पर्याप्त्या इति परिआप्त्यै मध्यतो अनुष्टुभा अनुष्टुभा वाक् अनुष्टुभेत्यनोस्तुभा वाग्वै अनुष्टुप् अनुष्टुप् तस्मात् अनुष्टुभित्यनोस्तुप् तस्मात् मध्यतो वाचा वदामो गायत्र्या प्रथमया परिलिखति लिखत्यथ अनुष्टुभाथ अनुष्टुभेत्यनोस्तुभा अथ त्रिष्टुभा तेजः तेजो वै गायत्री यज्ञः यज्ञोऽनुष्टुगे अनुष्टुगिन्द्रियम् अनुष्टुगित्यनोस्तुगे इन्द्रियम् त्रिष्टुप् तेजसा च चैव एवेन्द्रियेण इन्द्रियेण च चोभयतः उभयतो यज्ञम् परिगृह्णाति गृह्णाति देवस्य त्वा सवितुः प्रसव इति प्रसवे इति खनति प्रसूत्या अथो
सूत्या इति प्रसूत्यै अथो धूमम् अथो इत्यथो धूममेव एवैतेन एतेन जनयति जनयति ज्योतिष्मन्तम् ज्योतिष्मन्तम् वा त्वाग्नेः अग्ने सुप्रतीकम् सुप्रतीकमिति सुप्रतीकमिति सुप्रतीकम् इत्याह आह ज्योतिः ज्योतिरेव एवैतेन एतेन जनयति जनयति सः सोऽग्निः अग्निर्जातः जातः प्रजाः प्रजाः प्रजा इति प्रजाः शुचार्पयते अर्पयत्तं तन्देवाः देवा अर्धर्चेन शमयन् अर्धर्चेनेत्यर्धर्चेन अशमयन् शिवं प्रजाभ्यो हिकं सन्तन् प्रजाभ्यैति प्रजाभ्यः अहिकं सन्तमिति आह प्रजाभ्य एव प्रजाभ्यैति प्रजाभ्यः एवैनम् एनगुं शमयति द्वाभ्यां खणति प्रतिष्ठित्या अपां प्रतिष्ठित्या इति प्रतिष्ठित्यै अपां पृष्ठमसि असीति इति पुष्करपर्णमिति पुष्करपर्णम् आहरति हरत्यपापै पशो न सृजत तेऽस्मात् सृष्टाः पराञ्च आयन् तानग्निष्टो मे नाप्नोत् तानुच्चेन नाप्नोत् तान् षोडशि नाप्नोत् तान् रात्रिया नाप्नोत् तान् सन्धिना नाप्नोत् सोऽग्निमब्रवीत् इमान् मयीप्सेति तानग्निस्त्रिवृता सोमेन नाप्नोत् स इन्द्रमब्रवीत् इमान् मयीप्सेति तानिन्द्रः पञ्चदशेन सोमेन नाप्नोत् स विश्वान् देवानब्रवीत् इमान् मयीप्सतेति तानि विश्वे देव सप्तदशेन स्तोमेन नाप्नुवन् स विष्णुमब्रवीत् इमान् मयीप्सेति तानि विष्णुरेकविगंशेन स्तोमेनाप्नोत् वारवन्ति येन वारयत इदं विष्णुर्विचक्रम इति व्यक्रमत यस्मात् पशवः प्रप्रेव भ्रगुंसेरन् स एतेन यजेत यदाप्नोत् तदप्तोर्यामस्यात्तोर्यामत्वम् एतेन वै देवा जयित्वा निजित्वा यङ्कामम कामयन्त तमाप्नुवन् यङ्कामं कामयते तमेतेनाप्नोति हरिः ॐ श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।